रुद्राविने क्षेत्राणाम् पदये नमो नमः सूताय हन्त्यायवनानाम् पदये नमो नमो रोहिताय स्थपदये वृक्षाणाम् पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पदये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पदये नमो नम उच्चैर्घोषाय क्रन्दयते बद्धीनाम् पदये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पदये नमः नमः सखमाणाय निव्याधिन आव्याधिनीनाम् पदये नमो नमः प्रभुभाय निषङ्गिने स्तेनानाम् पदये नमो नमो निषङ्गिन इषुधिमते तस्कराणाम् पदये नमो नमो वञ्चते परिवञ्चते स्थायूनाम् पदये नमो नमो निजैरमे परिचरायारण्यानाम् पदये नमो नमः सृगाभिभ्यो जिगाधुम् सद्भ्यो मुष्णताम् पदये नमो नमो सिमभ्यो नक्तञ्चर